हरे ओम नमः सर्वेभ्यः अद्य विंशत्युत्तरद्विसहस्रतमवर्षस्य मे मासस्य त्रिंशत्तमे दिनाङ्के गीताप्रवेशस्य चतुश्चत्वारिंशत्तमकक्षार्थं सर्वेभ्यः स्वागतम्। गतकक्षायाः पुनःस्मरणम् एकवारं दृष्ट्वा वयम् अग्रे चरामः। तत्र दशमे पाठे ततो दुःखतरं मुख्यम् इत्यस्मिन् पाठे तत्र तरप्तमपौ प्रत्ययौ तथा ईयसुन् इष्टनौ प्रत्ययौ एतान् प्रत्ययान् वयं दृष्टवन्तः। तत्र अस्मात् पाठात् आरभ्य अत्र तद्धितप्रकरणस्य अध्ययनम् अस्माभिः क्रियमाणं वर्तते। अत्र पुनः ईयसुन् इष्टन् प्रत्ययोः अपि तत्र अभ्यासः पुनः तत्र कथा इत्येवं वयं दृष्टवन्तः। अग्रे तद्धिताः इति एकवारं पुनःस्मरणार्थं पश्यामः। अत्र बहुविधप्रत्ययाः सन्ति भाषायाम् इति जानीमः। तत्र तद्धित इति प्रत्ययेन प्रातिपदिकात् नूतनप्रातिपदिकनिर्माणं भवति इति वयं दृष्टवन्तः। अत्र यथा तिङ् इति प्रत्ययं स्वीकुर्मः तत्र धातोः तिङ् प्रत्ययः भवति, तस्मात् क्रियापदस्य निष्पादनं क्रियते। तथैव तद्धितप्रत्ययेन प्रातिपदिकात् नूतनप्रातिपदिकनिर्माणं भवति इति जानीमः। अत्र तद्धितान्तः इति वदामश्चेत् तत्र पाठद्वयम् अस्माकं पाठ्यपुस्तके वर्तते। अत्र दशमः पाठः ततो दुःखतरं नुक्किम् इत्यत्र तरप्तमपो प्रत्ययो भवतः। तथैव नवदशे पाठे च तत्र युक्ताहारविहारस्य इत्यस्मिन् पाठे अपि अन्ये अवशिष्टप्रत्ययाः तत्र भवन्ति। तत्र प्रथमं तरप्तमपो यतः पूर्वं प्रातिपदिकात् एव भवतः इमौ प्रत्ययौ। पुनः उत्तम इति शब्दं स्वीकुर्मश्चेत् तत्र तस्मात् तरप्रत्यये कृते उत्तमतर, पुनः तमप्रत्यये कृते उत्तमतम इति भवति। पुनः उत्तमतरः, उत्तमतरा, उत्तमतरम् इत्येवं त्रिषु लिङ्गेषु अपि रूपाणि भवन्ति। तथैव उत्तमतम इत्यस्य अपि उत्तमतमः, उत्तमतमा, उत्तमतमम् इत्येवं त्रिषु लिङ्गेषु अपि रूपाणि भवन्ति। तथैव ईयसून् इष्टनौ प्रत्ययौ, पुनः अत्र तरप् सर्वदा यत्र द्वयोः एकस्य प्रकृष्टतया यदि वक्तुं विवक्षामहे तदानीं तरप्रत्ययस्य भवति। यदि अनेकेषु एकस्य प्रतीतिः भवति तदानीं तमप्रत्ययस्य प्रयोगः भवति इति ज्ञातवन्तः। तथैव अत्र अग्रे पुनः नूतनौ द्वौ प्रत्ययौ आस्ता, तत्र ईयसून् इष्ठन् इति यथा पूर्वं तत्र पुनः पटु इति प्रातिपदिकं वयं स्वीकृतवन्तः। तत्र ईयसुनि कृते तत्र पटीयस् इति रूपं, तथैव इष्टनि कृते पुनः पटिष्ठ इति रूपं भवति। पुनः पटीयस् इति सकारान्तप्रातिपदिकं, पटिष्ठ इति अकारान्तप्रातिपदिकं वर्तते। पुनः रूपाणि पटीयान्, पुनः पटीयसी, पुनः पटीयः इत्येवं रूपाणि भवन्ति। पुनः पुंलिङ्गे एव रूपाणि भिन्नानि भवन्ति, पटीयान्, पटीयांसौ, पटीयांसः, पटीयांसं, पटीयांसौ, पटीयसः एवं रूपाणि भवन्ति। पुनः अन्यत्र पटीयसि इत्यत्र नदीवत् रूपाणि, तथैव पटीयः इत्यत्र मनोवत् रूपाणि भवन्ति इति जानीमः। अग्रे पटिष्ठ इति यथा पूर्वम् अकारान्त शब्दः वर्तते, पटिष्ठः, पटिष्ठा, पटिष्ठम् इति रूपाणि भवन्ति। एवं वयम् अधीतवन्तः गतकक्षायां। पुनः अत्र ईयसुन् इष्टन् ईयसुनः अर्थः भवति यथा तरपः यः अर्थः भवति सः एव ईयसुनः अपि भवति इति जानीमः। तथैव इष्टनः अपि तमप्वत् अर्थः भवति इति जानीमः। परन्तु अत्र विशेषः कः इत्युक्ते ईयसुन् इष्टन् इमौ प्रत्ययौ सर्वदा गुणवाचनादेव प्रातिपदिकात् इमौ प्रत्ययौ भवतः इति जानीमः। अत्र तरप् तमपो सर्वदा सर्वेषां प्रातिपदिकानां
सर्वेभ्यः प्रातिपदिकेभ्यः तौ प्रत्ययौ विहीयते, परन्तु अत्र इयसुन् इष्टन् प्रत्ययो केवलं गुणवचनात् प्रत्ययात् प्रातिपदिकादेव भवतः इति जानीमः। अग्रे अत्र इयसुन् इष्टन् इति सामान्यतया तरप् तमपो इति स्वीकुर्मः, तरप् तमपोः प्रयोगः सरलः भवति, इयसुन् इष्टनोः प्रयोगः किञ्चित् क्लिष्टकरं भवति इति कारणेन अत्र केषाञ्चन विशिष्टरूपाणि विशेषरूपाणि भवन्ति, तेषाम् आवलिः अत्र दत्ता वर्तते। अत्र प्रिय, स्थिर, स्फिर, उरु, बहुल इत्येवं। पुनः अन्येषां कृते साक्षात् यथा पूर्वं प्रक्रियानुसारम् अत्र इयसु निष्ठन् प्रत्ययान्तरूपाणि भवन्ति इति स्मरामः। अस्तु, अग्रे चरामः। अत्र अग्रे ततो दुःखतरं नुकिम् इत्यस्मिन्नेव पाठे दशमे तत्र एतान् गीताश्लोकान् पठत, अत्र अर्जुन उवाच, अत्र श्लोकौ द्वौ भवतः, एकवारं वयं यथापूर्वं पठित्वा अवगन्तुं प्रयतामहे, नो चेत् तत्र केवलं यद् तत्र तद्धितान्त रूपं यदस्ति तस्य अवलोकनं वयं कुर्मः, पुनः तत्र अधः तस्य अर्थः अपि वर्तते, यदि शक्यते वयम् एकवारं पठित्वा अर्थं वदामः। अर्जुन उवाच, जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत् किं कर्मणि घोरे मां नियोजयसि केशव। अत्र जायसी इयसन् प्रत्ययः अस्ति, जायसी इस् जायसी ज्येष्ठत्वं श्रेष्ठ श्रेष्ठ प्रशंस एतयोः ज्याय इति आदेशः भवति। सो ज्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, ज्यायसि बेटर् यः श्रेष्ठ अस्ति कर्मणस्ति मता बुद्धि जनार्दन। सो अर्जुन इस् आस्किङ्ग् कृष्ण विच् इस् बेटर् विच् इस् बेटर् कर्मयोग और् बुद्धियोग तत् किं कर्मणि घोरे मां नियोजयसि केशव। सो इन् विच् घोरे कर्मणि इस् इन् विच् टेरबल् वर्क् मां नियोजयसि केशव, यु आर् इन्वाल्विङ्ग् मी केशव, हि इस् आस्किङ्ग् दट्। हियर् अत्र पश्यामश्चेत् कर्मणः अपेक्षया बुद्धिः ज्यायसि इति तत्र अवबोधः ज्ञातव्यः भवति। सो कम्पेर् टु कर्म द बुद्धि दट् इस् द ज्ञान योग इस् द ग्रेटर् दट्स् द मीनिङ्ग् हियर्। सो कर्मणः बुद्धिः ज्यायसि मता तत् किं देन् वै mam niyojayasi, so why are you involving me or appointing me in the ghora karma, that is if buddhi is better than karma why are you involving me in this terrible karma, is it terrible karma? So here if you see in the second chapter he talks about the jnana yoga and the third chapter he talks about the karma yoga, right? So he explained everything about jnana yoga and he says now so where if buddhi is better than karma then why are you involving me in the in this bad karma, that's what Arjuna is pushing here. Astu mam agre patati va yamasreneva vakyena buddhim mohayasiva me tadekam vada nischitya
येन श्रेयोः माप्नुया श्रेयो अहम् आप्नुया अत्र श्रेयः श्रेयः यसुन् श्रेयस् प्रत्ययसुन् प्रत्ययः रामश्रेणेन वाक्येन बुद्धि मोहयसि मे तदेकं वद निश्चित्य येन सो अस्तु वाक्येन सम् words Vyamishrena is what mixed Vyamishrena is a conflicting or causing conflict yeah that kind of words you are telling and you are telling those kind of words and you are actually introducing moha and the buddhi and confusing moha confusion actually. Yes no not yeah moha yeah confusion is Buddhim, you are confusing my intelligence. Correct. Buddhi and here, tadekam vada nischitya. So, nischitya. So, tell me one way. Correct. Tell me one. Tell me one. Aham. Ena shreyaha aham apnuyam. By which I get the shreya. Or I attain the shreya. अस्तु महोदय सो हियर भगवान् श्रीकृष्णः अर्जुनम् उद्दिश्य कर्मणः महत्त्वं विवृणोति ततः बुद्धेः महत्त्वमपि वर्णयति तदा अर्जुनः भ्रान्तः भवति सः निश्चिततया ज्ञातुम् इच्छति यत् बुद्धिकर्मणोः का ज्ञायसि इत्युक्ते प्रशस्यतरा इति द्वयोः का प्रशस्यतरा इति प्रष्टुं ज्ञायसि इति शब्दस्य प्रयोगः अत्र कृतः वर्तते अत्र भगवान् समाधानं वदति कर्ममार्गः ज्ञानमार्गः च इति द्वौ मार्गौ तत्र ज्ञानिनां ज्ञानमार्गः उचितः इतरेषां कर्ममार्गः एव श्रेयान् अत्र कोऽपि कर्म अकुर्वन् क्षणमपि स्थातुं न शक्नोति अतः सर्वथा नियतं कर्म कर्तव्यमेव तस्मात् अकर्मणोः कर्म क्षम्यतां तस्मात् कर्म अकर्म अकर्मणोः कर्म एव ज्यायः अत्र ज्यायः इति पुनः नपुंसकलिङ्ग ज्यायस् इति प्रातिपदिकात् भवति पुनः श्रेयान् इति श्रेयस् इति प्रातिपदिकात् पुंलिङ्गे पुनः ज्यायसि इति पुनः ज्यायस् इति प्रातिपदिका स्त्रीलिङ्गे ज्यायसि पुनः प्रशस्यतरा इति तरप्रत्ययः तत्र एवं ज्ञातुं शक्नुमः अग्रे केचन अभ्यासाः अत्र सन्ति एतत् सङ्ख्याकेषु गीताश्लोकेषु उपयुक्तानि तरत्तमप्रत्ययान्तानि इयसून् इष्टन् प्रत्ययान्तरूपाणि वा अन्विष्यत तथैव उचितैः तरप्तमप्रत्ययान्तैः ईयसु निष्ठन् प्रत्ययान्तैः वा रिक्तस्थानानि पूरयत सो अत्र साक्षात् यदि श्लोकं वयं पश्यामः तत्र अवगन्तुम् शक्यते अस्माभिः यदि अत्रैव कर्तुं भवन्तः इच्छन्ति अत्रैव कर्तुमपि शक्नुमः सो ऐ हेव् आल्रेडि लिस्टेड् हियर् आल् द श्लोक नम्बर्स् गिवन् आन् द एक्ससैज् it's up to you whether you want to go through these shlokas here or we will go through at homework so shall we go through or I will take it later mahodaya purvatana abhyase sandeha asti yes Here, all the things are, there are two things for comparison, that is why they use that yasuna. Satyam. So, there is no use of ishtan pratyaya here, No, because it's mostly they compare the karma and buddhi in one place and the karma and the karma. Astu. So, only yasuna. Astu maavati. Thank you.
I will do one thing. Maybe we'll take it as a homework. I have anyway listed on all the shlokas. You just find out the corresponding number and look back in the list here and identify the corresponding ASON Ishtan Pratyaya Rupam or any other Tadita Rupam here. So let's do that exercise, and if you have any queries, let's bring it up in the next class or maybe through WhatsApp or forum. Let's do that exercise. Yeah, that's all for today. Thank you. Thanks for watching this video online. For any queries or to interact with teachers or co-students, please log in to forum.sanskrit.today. Subscribe to this channel Sanskrit.today to watch more videos like this. Share this video with your friends and interested people or group, and make use of the comment section below the video. If you have any queries or feedback or suggestions about this session or the series, you can post it on our comment section and finally like this video. Thank you. Thanks for watching this video online. Let us meet in the next session. Dhanyavadaha.